ನಮಸ್ಕಾರ ಭಕ್ತರೇ ಬುಧವಾರದ ಈ ದಿನ ನಾವು ಶ್ರೀ ವರಾಹದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳೋಣ ಈ ಮಂತ್ರವು ನಮಗೆ ಶ್ರೀಮದ್ ಭಾಗವತ ಮಹಾಪುರಾಣದಲ್ಲಿ ಸಿಗುತ್ತದೆ ಈ ಮಂತ್ರವನ್ನು ಪೂರ್ತಿ ನೂರ ಎಂಟು ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳಿದರೆ ಎಲ್ಲ ರೀತಿಯ ದೋಷ ಹಾಗೂ ಕಷ್ಟಗಳು ದೂರವಾಗುತ್ತವೆ ಆಸ್ತಿ ವಿವಾದ ಅಂತ್ಯ ಕಾಣುತ್ತದೆ ಮನೆಯಲ್ಲಿ ಜಗಳಗಳಿದ್ದರೆ ಅದು ದೂರವಾಗುತ್ತದೆ ಹಾಗೂ ಜೀವನ ಮತ್ತು ಮನಸ್ಸಿನಲ್ಲಿ ಪ್ರಸನ್ನತೆ ತುಂಬಿರುತ್ತದೆ ಈ ಮಂತ್ರವನ್ನು ಪ್ರತಿ ಬುಧವಾರ ಕೇಳಿದರೆ ಜಾಗ ಖರೀದಿಸುವ ಶುಭ ಸೌಭಾಗ್ಯ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ मन्त्रवन्नु मन्त्र मू भगवद्गीतया ज्ञान पोण श्लोकव हीगिते तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मय्यर्पितामनुबुद्धिः मामे वैश्यस्य संशयम् ಈ ಶ್ಲೋಕದ ಅರ್ಥ ಹೀಗಿದೆ ಆದ್ದರಿಂದ ಯಾವಾಗಲೂ ನನ್ನನ್ನು ಸ್ಮರಿಸು ಹಾಗೂ ಯುದ್ಧ ಮಾಡು ನನ್ನಲ್ಲಿಯ ಮನಸ್ಸು ಬುದ್ಧಿಗಳನ್ನು ಅರ್ಪಿಸಿದವನಾದರೆ ನಿಸ್ಸಂಶಯವಾಗಿ ನನ್ನನ್ನು ಹೊಂದುವಿ ಎಂದು ಭಕ್ತರೇ ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರವಿರುವ ಬೆಲ್ ಬಟನನ್ನು ಒತ್ತಿ ಮಂತ್ರ ಕೇಳುವಾಗ ಕಾಪಾಡಿ ವರಾಹ ದೇವರೇ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಮತ್ತು ವಿಡಿಯೋಗೆ ಲೈಕ್ ಮಾಡಿ ಭಕ್ತರೇ ಕಣ್ಣು ಮುಚ್ಚಿ ಮಂತ್ರವನ್ನು ಪೂರ್ತಿ ನೂರ ಎಂಟು ಸರ್ತಿ ಕೇಳಿ त्रयीमयं रूपमिदं च सौकरं भूमण्डलेनाथ दताध्रतेन ते त्रयीमयं रूपमिदं च सौकरं भूमण्डलेनाथ दतायैमयं रूपमिदं च सौकरं भूमण्डलेनाथ दताध्रतेन ते त्रयीमयं रूपमिदम् च सौकरम् भूमण्डले नाथ दताध्रतेन ते त्रयीमयं रूपमिदं च सौकरम् भूमण्डलेनाथ दताध्रतेन ते त्रयीमयं रूपमिदं च सौकरम् भूमण्डलेनाथ दताध्रतेन ते त्रयिमयं रूपमिदम् भूमण्डले नाथ दतान ते त्रयीमयं रूपमिदं च सौकरम् भूमण्डलेनाथ दताध्रतेन ते त्रयीमयं रूपमिदं च सौकरम् भूमण्डलेनाथ दताध्रतेन ते त्रयीमयं रूपमिदम् च सौकरम् भूमण्डले नाथ दताध्रतेन ते त्रयीमयं रूपमिदं च सौकरम् भूमण्डलेनाथ दताध्रतेन ते त्रयीमयं रूपमिदं च सौकरम् भूमण्डलेनाथ दताध्रतेन ते त्रयीमयं रूपमिदम् च सौकरम् भूमण्डले नाथ दताध्रतेन ते त्रयीमयम् रूपमिदम् च सौकरम् भूमण्डलेनाथ दताध्रतेन ते त्रयीमयम् रूपमिदम् च सौकरम् भूमण्डलेनाथ दताध्रतेन ते

भूमण्डले नाथ दतान ते त्रयीमयं रूपमिदं च सौकरम् भूमण्डलेनाथ दतान ते त्रयीमयं रूपमिदं च सौकरम् भूमण्डलेनाथ दताज्रतेन ते त्रयीमयं रूपमिदम्

च सौकरम् भूमण्डले नाथ दताध्रतेन ते त्रयीमयम् रूपमिदम् च सौकरम् भूमण्डलेनाथ दताध्रतेन ते त्रयीमयम् रूपमिदम् च सौकरम् भूमण्डलेनाथ दताध्रतेन ते त्रयीमयम् रूपमिदं च सौकरम् भूमण्डलेनाथ दताध्रतेन ते त्रयीमयं रूपमिदं च सौकरम् भूमण्डलेनाथ ददाे त्रयीमयं रूपमिदं च सौकरम् भूमण्डलेनाथ दताध्रतेन ते त्रयीमयं रूपमिदम् ण्डलेनाथ दताज्रतेन ते त्रयीमयं रूपमिदं च सौकरम् भूमण्डलेनाथ दताज्रतेन ते त्रयीमयं रूपमिदम् च सौकरम् भूमण्डले नाथ दताध्रतेन ते त्रयीमयम् रूपमिदं च सौकरम् भूमण्डलेनाथ दताध्रतेन ते त्रयीमयम् रूपमिदं च सौकरम् भूमण्डलेनाथ दताध्रतेन ते त्रयीमयं रूपमिदम् च सौकरम् भूमण्डले नाथ दतान ते त्रयीमयं रूपमिदं च सौकरम् भूमण्डलेनाथ दताध्रतेन ते त्रयीमयं रूपमिदं च सौकरम् भूमण्डलेनाथ दताद्रतेन ते त्रयीमयं रूपमिदम् भूमण्डले नाथ दतान ते त्रयीमयम् रूपमिदम् च सौकरम् भूमण्डलेनाथ दताध्रतेन ते त्रयीमयम् रूपमिदम् च सौकरम् भूमण्डलेनाथ दताध्रतेन ते त्रयीमयम् रूपमिदम् च सौकरम् भूमण्डलेनाथ दताध्रतेन ते त्रयैमयम् रूपमिदम् च सौकरम् भूमण्डलेनाथ दताध्रतेन ते त्रयीमयम् रूपमिदम् च सौकरम् भूमण्डलेनाथ दताध्रितेन ते त्रयीमयं रूपमिदं च सौकरं भूमण्डलेनाथ दतान ते त्रयीमयं रूपमिदं च सौकरं भूमण्डलेनाथ दतायीमयं रूपमिदं च सौकरं भूमण्डलेनाथ दताध्रतेन ते त्रयीमयं रूपमिदम् च सौकरम् भूमण्डले नाथ दताध्रतेन ते त्रैमयं रूपमिदं च सौकरम् भूमण्डलेनाथ दताध्रतेन ते त्रयीमयं रूपमिदं च सौकरम् भूमण्डलेनाथ दताध्रतेन ते त्रैमयं रूपमिदम्

भूमण्डले नाथ दतान ते त्रयीमयम् रूपमिदम् च सौकरम् भूमण्डलेनाथ दताध्रतेन ते त्रयीमयं रूपमिदं च सौकरम् भूमण्डलेनाथ दताध्रतेन ते त्रयीमयं रूपमिदम् च सौकरम् भूमण्डले नाथ दताध्रतेन ते त्रयीमयं रूपमिदं च सौकरम् भूमण्डलेनाथ दताध्रतेन ते त्रयीमयं रूपमिदं च सौकरम् भूमण्डलेनाथ दताध्रतेन ते त्रैमयं रूपमिदम् च सौकरम् भूमण्डले नाथ दतान ते त्रयीमयं रूपमिदं च सौकरम् भूमण्डलेनाथ दताध्रतेन ते त्रयीमयं रूपमिदं च सौकरम् भूमण्डलेनाथ दताध्रतेन ते त्रयीमयं रूपमिदम् च सौकरम् भूमण्डले नाथ दताध्रतेन ते त्रयीमयं रूपमिदं च सौकरम् भूमण्डलेनाथ दताध्रतेन ते त्रयीमयं रूपमिदं च सौकरम् भूमण्डलेनाथ दताध्रतेन ते त्रयीमयं रूपमिदम् भूमण्डले नाथ दताध्रतेन ते त्रयीमयं रूपमिदं च सौकरम् भूमण्डलेनाथ दताध्रतेन ते त्रयीमयं रूपमिदं च सौकरम् भूमण्डलेनाथ दताध्रतेन ते त्रयीमयं रूपमिदम्

भूमण्डले नाथ दतान ते त्रयीमयं रूपमिदं च सौकरम् भूमण्डलेनाथ दतान ते त्रयीमयं रूपमिदं च सौकरम् भूमण्डलेनाथ दताध्रतेन ते त्रयीमयं रूपमिदम् च सौकरम् भूमण्डलेनाथ दता धृतेन ते त्रैमयम् रूपमिदम् च सौकरम् भूमण्डलेनाथ दता धृतेन ते त्रैमयम् रूपमिदम् च सौकरम्

च सौकरम् भूमण्डले नाथ दतान ते त्रयीमयं रूपमिदं च सौकरम् भूमण्डलेनाथ दताध्रतेन ते त्रयीमयं रूपमिदं च सौकरम् भूमण्डलेनाथ दताध्रतेन ते त्रयीमयं रूपमिदम् भूमण्डले नाथदताध्रतेनते त्रैमें रूप नितम् चसौ करम् भूमण्डले नाथदताध्रतेनते त्रैमें रूपमिदम् चसौ करम् भूमंडले नाथदताध्रतेनते जोगें त्रैमें रूपमिदम् चसौ करम् भूतम् चसौ करम् भूमंडले

च सौकरम् भूमण्डले नाथ दताध्रतेन ते त्रयीमयम् रूपमिदं च सौकरम् भूमण्डलेनाथ दताध्रतेन ते त्रयीमयं रूपमिदं च सौकरम् भूमण्डलेनाथ दताध्रतेन ते त्रयीमयं रूपमिदम् च सौकरम् भूमण्डले नाथ दतान ते त्रयीमयं रूपमिदं च सौकरम् भूमण्डलेनाथ दताज्रतेन ते त्रयीमयं रूपमिदं च सौकरम् भूमण्डलेनाथ दताज्रतेन ते त्रयीमयं रूपमिदम् भूमण्डले नाथ दतान ते त्रयीमयम् रूपमिदम् च सौकरम् भूमण्डलेनाथ दताध्रतेन ते त्रयीमयम् रूपमिदम् च सौकरम् भूमण्डलेनाथ दताध्रतेन ते